वेदान्तेषु यमाहुरेक पुरुषम् वेदान्तेषु यमाहुरेक पुरुषं व्याप्य स्थितं रोदसी यस्मिन्नीश्वर इत्यनन्य विषयः शब्दो यथार्थाक्षर अन्तर्यश्च मुमुक्षुभिरे नियमिता प्राणादिभिरे मृग्यते सस्थाणुः स्थिरभक्तियोगसुलभो निःश्रेयसा यास्तु वः निःश्रेयसा यास्तु वः निःश्रेयसा यास्तु वः। ओम योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधर स्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं नमो भगवते पुरुषाय तुभ्यम्। अस्य ज्ञानसत्रस्य अध्यक्षपदम् अलङ्कुर्वाणाः अस्मद् अपेक्षया वयसा कनिष्ठाः अपि ज्ञानेन वरिष्ठाः अत एव अस्माकं प्रेष्ठाः आचार्याः मणिद्रविडमहाभागाः। किञ्च एतदपि वच्मि यत् यस्मात् विश्वविद्यालयात् अयं जनः सम्प्राप्तोऽस्ति तस्मादेव विश्वविद्यालयात् तस्मादेव संकायात् एभिः मणिद्रविडमहाभागैः स्वीयं शोधकार्यं मीमांसादर्शने सम्पादितम् इति कृत्वा वयं गौरवम् अनुभवामः। किञ्च सम्प्रति ते न सन्ति पूर्ववक्तारः आचार्याः लक्ष्मीताताचार्यमहाभागाः। इमे पण्डितचरितः सम्प्राप्ताः डॉक्टर बेहरा महाभागाः। अस्माकं सौभाग्येन अस्माकं पुरतः विद्यमानाः विवेकानंद विश्वविद्यालयस्य माननीयाः कुलपतयः पूज्याः स्वामिपादाः। किञ्च यैः स्वामिपादैः अस्य ज्ञानसत्रस्य इदं प्रथमतया अद्य प्रातः उद्घाटनं विहितं तेपि पूज्याः स्वामिचरणाः अन्ये च स्वामिचरणाः। अस्मत् सौभाग्येन बहोः कालात् पूर्वं येषां दर्शनं गुरुवायूर् क्षेत्रे तावत् गुरुवायूर् विद्यापीठे अस्माभिः कृतमासीत्। ते अस्माकं पूज्याः आचार्याः गुरुवायूर् विद्यापीठस्य पूर्व प्राचार्याः आचार्याः स्वामीनाथन् महाभागाः। अस्माकं पुरतः विद्यमानाः आचार्याः श्रीरामशर्मा महाभागाः। अस्माकं मित्रवर्याः आचार्याः श्रीपादसुब्रह्मण्यं महाभागाः। किञ्च अत्र समुपस्थिताः सर्वेपि मनीषिणो विद्वांसः भ्रातरो भगिन्यश्च। इदानीं श्रीमद्भिः पूर्ववक्तॄणां तावत् मन्तव्यं श्रुतम्। ईश्वर विषयेपि किंचित् अभिमतं तैरत्र प्रस्तुतं। सांख्य दर्शनं निरीश्वरवादी दर्शनमिति। सांख्य दर्शनम् ईश्वरं न स्वीकरोति इति एभिरपि उक्तम्। आचार्य ताताचार्य महाभागैरपि उक्तं। न केवलम् एभिरुक्तम् अपि तु काचित् परम्परा अपि तथा वदति। अतः तद् भिन्नमेव किंचित् मतम् अयं जनः प्रस्तौति। तत्र नायं जनः प्रमाणं
अपितु शास्त्रं प्रमाणम्। अतः मया यः निबन्धः संस्कृतभाषया अत्र प्रस्तूयते तत्र इदं प्रथमतया मया लिखितं वर्तते। प्रातःकाले स्वामिपादैः उक्तं यत् साङ्ख्यदर्शनं प्राचीनतमं दर्शनं वर्तते, कपिलः एव प्रथमः आचार्यः इति। तत् न केवलं श्रीमद्भिः उक्तं, परम्परापि तथैव स्वीकरोति। अत एव मया लिखितं भारतीयदर्शनेषु साङ्ख्यदर्शनं सर्वप्राचीनं दर्शनम् अस्ति, यस्य प्रवर्तकः आचार्यः परमर्षिः कपिलः इति विशेषणं तत्र शास्त्रेषु वर्तते। परमर्षः कपिलो वर्तते। योगदर्शनं साङ्ख्यदर्शनस्य समानतन्त्ररूपेण सर्वैरपि दार्शनिकैः स्वीक्रियते। किन्तु यत्र साङ्ख्यदर्शनं 25 तत्त्वानि स्वीकरोति, तत्र योगदर्शनं 26 तत्त्वानि। एकत्र साङ्ख्यं निरीश्वरवादी दर्शनमित्युच्यते, अपरत्र योगदर्शनं सेश्वरं सेश्वर साङ्ख्यं वा इति उच्यते। एवं सति उभयोः दर्शनयोः, ईश्वरवादी निरीश्वरवादी दर्शनयोः साङ्ख्ययोगयोः समानतन्त्रत्वं कथं स्यात् इति कश्चन प्रश्नः समुदेति। वस्तुतः अस्मद्दृष्ट्या प्रायेण 32 वर्षाणि यावत् साङ्ख्यदर्शनं योगदर्शनं च अधीत्य किञ्चित् अध्याप्य च यद् अनुभूयते मया तदेव अत्र शास्त्रदृष्ट्या मया प्रस्तूयते। वस्तुतः साङ्ख्यदर्शनम् अपि न ईश्वरविरोधि दर्शनम् इति उभयोः साङ्ख्ययोगदर्शनयोः अन्तःसम्बन्धविवेचनेन सुस्पष्टं स्यात्। अतोऽत्र साङ्ख्ययोगदर्शनयोः कः अन्तःसम्बन्धः इति विषये मया किञ्चिदत्र विचार्यते। तत्र द्वयोः दर्शनयोः प्रथमः यः अन्तःसम्बन्धो वर्तते, उभयोरपि दर्शनयोः समानप्रवर्तकत्वम्। साङ्ख्ययोगयोः उभयोरपि दर्शनयोः समानप्रवर्तकत्वम्। कुतः? साङ्ख्ययोगयोरुभयोरपि दर्शनयोर्मूलतः प्रवर्तकः आचार्यः एक एव वर्तते। साङ्ख्यदर्शनस्य प्रवर्तकः आचार्यः परमर्षिः कपिलः इति सर्वजनविदितः। किञ्च योगदर्शनस्य प्रवर्तकः आचार्यो महर्षिः पतञ्जलिरिति अपि सर्वजनविदितः, सर्वजनप्रसिद्धः वर्तते। किन्तु भवन्तः जानन्ति यत् महर्षिणा पतञ्जलिना यत् योगसूत्रं विरचितं तत्र प्रथमं सूत्रं वर्तते। आचार्याः अयं जनः क्षन्तव्यः, भवद्विरोधे किञ्चित् वच्मि। भवद्भिः प्रतिपादितं साङ्ख्यदर्शनं निरीश्वरवादी इति, अहं प्रतिपादयितुं प्रयते यत् साङ्ख्यदर्शनं सेश्वरदर्शनमिति। भवतु, तत्र भवन्तः सर्वेपि जानन्ति यत् योगदर्शनस्य प्रथमं सूत्रं वर्तते अथ योगानुशासनमिति। अस्य सूत्रस्य व्याख्याप्रसङ्गे व्याख्यातृभिः तावत् अनुशासनपदस्य यद् व्याख्यानं कृतं तत् तावत् श्रीमद्भिः ध्येयम्। अनुशासनं शिष्टस्य शासनम् अनुशासनमिति। शिष्टस्य अर्थात् पूर्वम् उपदिष्टस्य शास्त्रस्य विषयस्य पुनः शासनम् अर्थात् पुनः उपदेशः तावत् अनुशासनपदेन उच्यते। सम्प्रति अयं प्रश्नः समुदेति यत् केन पूर्वं शिष्टस्य योगशास्त्रस्य अनुशासनम् अर्थात् पश्चात् उपदेशः महर्षिणा पतञ्जलिना कृतः इति। एतद्विषये व्याख्यातृभिः आचार्यवाचस्पतिमिश्रमहाभागैः आचार्यविज्ञानभिक्षुभिः वाचस्पतिमिश्रमहाभागैः तत्त्ववैशारद्याम् आचार्यविज्ञानभिक्षुना च योगवार्तिके एतत् सम्यक्तया प्रतिपादितं। तत्र योगी याज्ञवल्क्यस्य एकं तावत् पद्यम् उद्धृतं वर्तते, पद्यांशः। हिरण्यगर्भो योगस्य वक्ता नान्यः पुरातनः इति।
सम्प्रति इयं जिज्ञासा भवति, कोऽयं हिरण्यगर्भः? वस्तुतः कपिल एव हिरण्यगर्भो वर्तते, कपिल एव हिरण्यगर्भो वर्तते। तर्हि भवन्तः प्रक्ष्यन्ति तत्र किं प्रमाणम्? अपि भवान् एवमेव प्रलापं करोति अथवा तत्र किमपि प्रमाणमपि अस्ति? तद्विषये महाभारते उक्तं वर्तते, विद्या सहायवन्तम् आदित्यस्थं समाहितं कपिलं प्राहुराचार्याः सांख्यनिश्चितनिश्चिताः हिरण्यगर्भो भगवान् एष छन्दसि सुस्तुतः। हिरण्यगर्भो भगवान् एष कपिलः, हिरण्यगर्भो भगवान् एष छन्दसि सुस्तुतः, सोऽहं योगरतिर्ब्रह्मन् योगशास्त्रेषु शब्दितः इति। भगवता न केवलं महाभारतमेव प्रमाणं, भगवान् शङ्कराचार्यः अपि प्रमाणं वर्तते। भगवता शङ्कराचार्येणापि श्वेताश्वतरोपनिषद्भाष्ये कपिलहिरण्यगर्भयोर् अभिन्नत्वम् अङ्गीकृतं वर्तते। तद्यथा कपिलो ग्रज इति पुराणवचनात् कपिलो हिरण्यगर्भो वा व्यपदिश्यते इति। एतावता तैरपि पुराणवचनमिदं स्वीक्रियते इति प्रतिभाति। किञ्च आचार्य वाचस्पतिमिश्र महाभागाः सार्वभौमाः दार्शनिकाः आसन्। सर्वेषु शास्त्रेषु अप्रतिहतगतयः ते सन्ति। किञ्च तेषाम् इदमपि वैशिष्ट्यं श्रीमद्विज्ञायते, यस्य दर्शनस्य ते तावत् व्याख्यानं कुर्वन्ति तर्हि तद्दर्शनरीत्या एव ते व्याख्यानं कुर्वन्ति। सांख्ये न्यायस्य न्याये सांख्यस्य, न्याये वेदान्तस्य वेदान्ते न्यायस्य, तत्र सांकर्यं नैव क्रियते तैः। तर्हि एतद् वैशिष्ट्यं तेषां विदुषां वर्तते। तैः आचार्य वाचस्पतिमिश्र महाभागैः तत्र योगदर्शनस्य तत्त्वविशारदी टीकायाम् एतद् उक्तं वर्तते। आदिविद्वान् निर्माणचित्तमधिष्ठाय इत्यादि पंचशिखसूत्रं किमपि वर्तते, तस्य व्याख्यानावसरे कपिलहिरण्यगर्भयोर् अभिन्नत्वम् एभिः तावत् शब्दैः प्रतिपादितं तैः। कपिलो नाम विष्णोर अवतार विशेषः प्रसिद्धः। स्वयंभुर हिरण्यगर्भः, तस्यापि सांख्ययोग प्राप्तिर्वेदे श्रूयते। नाहं वदामि, आचार्यः वाचस्पतिमिश्रः वदति। स एव ईश्वरः आदिविद्वान् कपिलो विष्णुः स्वयंभूरिति भावः। योगदर्शनस्य एके टीकाकाराः वर्तन्ते, भास्वतीकाराः, स्वामिनः हरिहरानन्दारण्यमहाभागाः, पश्चात् हरिहरानन्दरण्यमहाभागाः वर्तन्ते। तैरपि कपिलहिरण्यगर्भयोः एभिः शब्दैः स्पष्टतया अभिन्नत्वं प्रतिपादितं। हिरण्यगर्भोऽत्र परमर्षेः कपिलस्य संज्ञाभेदः। हिरण्यम् अत्युज्ज्वलं प्रकाशशीलं ज्ञानं धर्मः गर्भः अन्तःसारो यस्य स हिरण्यगर्भः पूर्वसिद्धो विश्वाधीशः भगवतः कपिलस्यापि धर्मज्ञानादीनां सहजातत्वात्, यथा श्रीमद्भिः प्रातःकाले उक्तं, धर्मज्ञानादीनां सहजातत्वात् स श्रद्धावद्भिः ऋषिभिः हिरण्यगर्भाख्यया पूजितः इति तस्यापि हिरण्यगर्भसंज्ञा। भगवता कपिलेनैव प्रवर्तितः सांख्ययोगः। तत्र सांख्ये 25 तत्त्वानि सम्यक् विवृतानि, योगे च तत्त्वानाम् उपलब्ध्युपायः विवृतः। अतः उक्तं सांख्ययोगौ पृथक् बालाः न पठन्ति, पृथक् बालाः प्रवदन्ति न पंडिताः। श्रीमद्भगवद्गीतायाम् उक्तं सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पंडिताः। बाला एवं वदन्ति, न तु पंडिताः एवं वदन्ति सांख्ययोगौ पृथक् इति। एकत्र कपिलः आदिविद्वान् परमर्षिः, अपरत्र च कपिलः सिद्धेशः निर्माणचित्तस्य अधिष्ठातापि कथितः। यथा च इदं पंचशिखाचार्यसूत्रम् आदिविद्वान्, अत्र आदिविद्वान् इति पदस्य प्रयोगः कृतः। आदिविद्वान् निर्माणचित्तमधिष्ठाय कारुण्यात् भगवान् परमर्षिः आसुरये जिज्ञासमानाय तन्त्रं प्रोवाच इति। श्रीमद्भगवद्गीतायामपि कपिलः सिद्धः इत्युक्तः। गान्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः इति। श्रीमद्भागवते च कपिलः परमर्षिः सिद्धेशः सांख्ययोगयोः प्रवर्तकश्च
वर्णितः तद्यथा कपिलं परमर्षिं च यं प्राहुर्यतयः सदा अग्निः स कपिलो नाम सांख्ययोगप्रवर्तकः पंचमः कपिलो नाम सिद्धेशः कालविप्लुतं प्रोवाचासुरये सांख्यं तत्त्वग्राम विनिश्चयम् इति। एवं एभिः प्रमाणैः हिरण्यगर्भ कपिलयोः कपिल हिरण्यगर्भयोः ऐक्यं तावत् सिद्ध्यति। अतएव उभयोः दर्शनयोः समानतन्त्रत्वमपि सिद्ध्यति। कदाचित् प्राचीनकाले सांख्यं योगश्च इति एकस्यैव दर्शनस्य सांख्ययोगम् इति समुदितं नाम आसीत्। अस्माकं गुरुचरणाः आसन् आचार्याः श्रीनारायणमिश्रमहाभागाः तैरयं जनः एवमेव अध्यापितः। यत् वस्तुतः प्राचीनकाले उभयोरपि दर्शनयोः समुदितं नाम सांख्ययोगमिति आसीत्। तथ्यमिदं श्वेताश्वतरोपनिषदः श्रीमद्भगवद्गीतायाश्च निम्नलिखितवचनैरपि सुस्पष्टं भवति। तत्कारणं सांख्ययोगाभिपन्नं ज्ञात्वादेवं मुच्यते सर्वपाशै। तत्र सांख्ययोगाभिपन्नम् इति एकत्र उक्तं तत्र श्वेताश्वतरोपनिषदि। किञ्च भगवद्गीतायामपि सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यगुभयोर्विन्दते फलं यत् सांख्यैः प्राप्यते स्थानं तद् योगैरपि गम्यते एकं सांख्यं च योगं च। एकम् एकमिति पदस्य वैशिष्ट्यं वर्तते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। सम्प्रति उभयोः दर्शनयोः समानप्रवर्तकत्वे समानतन्त्रत्वे च सिद्धे इयमत्र जिज्ञासा भवति। यत् सांख्यदर्शनं निरीश्वरवादी दर्शनं योगदर्शनं सेश्वरम् इति समानप्रवर्तकत्वे समानतन्त्रत्वे च कथमुपपद्येत। तत्र सांख्यदर्शनस्य शेश्वरत्व निरीश्वरत्व विमर्शः अस्माभिः एवं क्रियते। चिरकालात् अयं कश्चित् प्रवादः प्रचलितो वर्तते यत् कापिलसाङ्ख्यं निरीश्वरवादी दर्शनं वर्तते योगदर्शनं च ईश्वरवादी दर्शनमिति। प्रवादेऽस्मिन् कारणद्वयं वर्तते। एकं कारणं किं वर्तते? प्रथमं कारणं परमर्षेः कपिलाद् अनन्तरं नैके एवं विधाः आचार्याः सञ्जाताः येषां कतिपयविषयेषु कपिलस्य विचारैः सह मतभेदः आसीत्। तेषु प्रमुखः आचार्यः वार्षगण्यो वर्तते। यद्यपि वार्षगण्यस्य न कोऽपि ग्रन्थः उपलभ्यते तथापि सांख्यस्य व्याख्याग्रन्थेषु वार्षगण्यस्य केचन सन्दर्भाः समुद्धृताः दृश्यन्ते। यान् सन्दर्भान् आधृत्य वार्षगण्यस्य विचाराः अवगन्तुं शक्यन्ते। युक्तिदीपिकायां वार्षगण्यस्य वचनमिदमुद्धृतं वर्तते। प्रधानप्रवृत्तिरप्रत्यया पुरुषेण परिगृह्यमानादि सर्गे वर्तते। अर्थात सृष्ट्यादौ प्रधानस्य प्रवृत्तिः चेतनरहिता। चेतनस्य तत्र किमपि तावत् कापि भूमिका तत्र नास्ति, चेतनरहिता भवति। अस्येदं तात्पर्यम् आदिसर्गे पुरुषेण अपरिगृहीता अर्थात अननुगृहीता अप्रेरितैव प्रधानस्य प्रवृत्तिर्भवति इति वार्षगण्यः। एतावता सुस्पष्टं यद् वार्षगण्यः प्रधानस्य प्रवृत्तौ चेतनस्य प्रेरणायाः अपेक्षां नैव स्वीकरोति। फलतः जगन्नियन्त्रिरूपेण जगद् अधिष्ठातृरूपेण वा वार्षगण्यः ईश्वरं नैव स्वीकरोति। अत्रेदम् अवधेयं यत् जगद् उपादानकारणरूपेण जगदुपादानकारणरूपेण सांख्यम् ईश्वरं नैव स्वीकरोति, किन्तु जगदधिष्ठातृरूपेण ईश्वरं स्वीकरोत्येव। अतएव उक्तं स हि सर्ववित् सर्वकर्ता इति सांख्यसूत्रं वर्तते। एवमेव ईदृशेश्वरसिद्धिः सिद्धा इति एभिः सांख्यसूत्रैः सांख्यम् ईश्वरम् अङ्गीकरोति इति स्पष्टतया ज्ञातुं शक्यते। किञ्च द्वितीयं यत् कारणं वर्तते निरीश्वरवादी दर्शनमिति कथने, सांख्यं
निरीश्वरवादी दर्शनमिति कथनस्य द्वितीयं कारणम् ईश्वरासिद्धेः इति सूत्रं वर्तते। सांख्यसूत्रेषु ईश्वरासिद्धेः इति एकं सूत्रं वर्तते। वस्तुतः सूत्रमिदं दृष्ट्वा केषाञ्चित् विदुषाम् अयं भ्रमो जातः यद् इदं सूत्रम् ईश्वरं निराकरोति इति। वस्तुतः सन्दर्भज्ञानं विना सूत्रमिदम् आपाततस्तथा प्रतीयते। अतोऽत्र सूत्रस्य अस्य कश्चन सन्दर्भः मया प्रस्तूयते। सांख्यसूत्रस्य प्रथमाध्याये प्रत्यक्षप्रमाणस्य लक्षणं प्रस्तुतता सूत्रकारेण उक्तं यत् सम्बद्धं सत् तदाकारोल्लेखि विज्ञानं तत् प्रत्यक्षमिति। सांख्यदर्शनस्य या प्रत्यक्ष ज्ञान प्रक्रिया श्रीमद्भिः ज्ञायते अथ मया व्याख्यानः क्रियते, किन्तु अनेन सूत्रेण प्रत्यक्षस्य लक्षणं कृतम् ईश्वर प्रत्यक्षे अस्य लक्षणस्य अव्याप्तिर्भवति। अतः ईश्वर प्रत्यक्षे अव्याप्तेः आशंकायाम् उपस्थितायां केनापि नास्तिकेन कश्चन पूर्वपक्षः अत्र उपस्थापितः ईश्वरासिद्धेः इति। अयि भोः, यदा ईश्वर एव न सिद्धः, नास्तिकः कथयति अयि भोः यदा ईश्वर एव न सिद्धः तदा ईश्वरासिद्धेः ईश्वर प्रत्यक्षस्य प्रसंगः एव कुतः? भवद्भिः उक्तम् इदं यत् प्रत्यक्षलक्षणं तत्र ईश्वर प्रत्यक्षे अव्याप्तं भवति इति। पूर्वपक्षी कश्चन नास्तिकः वदति अयि भोः ईश्वर एव तु इदानीं यावत् न सिद्धः, असिद्धे ईश्वरे ईश्वर प्रत्यक्षस्य प्रश्नः एव कुतः उदेति इति। अतः ईश्वर प्रत्यक्षे अव्याप्तिशङ्कापि निर्मूला। एतेन इदं सुस्पष्टम् ईश्वरासिद्धेः पूर्वपक्षो वर्तते। ईश्वरासिद्धेः इति यत् सूत्रं तत् सूत्रं पूर्वपक्षो वर्तते, न तु सिद्धान्तपक्षः। अत एव च अस्य समाधानं कुर्वता सांख्यसूत्रकारेण अग्रे उक्तं यत् मुक्तबद्धयोरन्यतराभावात् न तत्सिद्धि न तस्याः ईश्वरासिद्धेः सिद्धि। ईश्वरासिद्धेः इति नास्तिकेन यदुक्तं तस्याः ईश्वरासिद्धेः सिद्धिर्न भवति। कुतः? मुक्तबद्धयोरन्यतराभावात्। न तु मुक्ते चेतने न वा बद्धे चेतने ईश्वरस्य अन्तर्भावः सम्भवति। अतएव मुक्तबद्धयोरन्यतराभावात् न तत्सिद्धिः। यतोहि दुःखत्रयाभाववन् नित्यैश्वर्याद्यनधिकरणचेतनत्वं मुक्तत्वं, दुःखत्रय विशिष्टचेतनत्वं तावत् बद्धत्वं। दुःखत्रयाभाववन् नित्यैश्वर्यादिवच्चेतनत्वं ईश्वरत्वं। मुक्तचेतनो यतोहि नित्यैश्वर्यवान् न भवति अतस्तत्र मुक्ते चेतने ईश्वरस्य अन्तर्भावो न सम्भवति। दुःखत्रय विशिष्टत्वाच्च बद्धचेतनेपि ईश्वरस्य अन्तर्भावः न सम्भवति। यतोहि ईश्वरो दुःखत्रयाभाववान् वर्तते, जीवस्तु दुःखत्रय विशिष्टः, बद्धजीवः दुःखत्रय विशिष्टः। अतएव च न तत्सिद्धिः अर्थात् न तस्याः ईश्वरासिद्धेः सिद्धिः। ईश्वरासिद्धेः इति पूर्वपक्षसूत्रस्य सिद्धिर्न भवति इति आशयः। एतावता पूर्वपक्षेऽस्मिन् अनुपपन्ने ईश्वरतत्त्वं स्वतः एव सिद्धं भवति इत्यहं मन्ये। किञ्च सांख्यदर्शनस्य समानतन्त्रेण योगदर्शनेन यदिदम् ईश्वरलक्षणं प्रस्तुतं, प्रातःकाले अस्माकं भगिनीभिः ईश्वरस्य तद्लक्षणमुक्तं क्लेशकर्म विपाकाशयेरपरामृष्टः पुरुषविशेषः ईश्वर इति। ईश्वरस्य किं लक्षणं कृतं? योगेनापि कुत्रचित् जगदुपादानकारणरूपेण ईश्वरस्य स्वीकृतिः न कृता, अपि तु तत्र ईश्वरस्य स्वीकृतिविषये कुत्र ईश्वरस्य चर्चा वर्तते तदहं वक्ष्यामि। तत्र पुरुषविशेषः इति, तत्रापि पुरुषविशेष ईश्वर इति सुस्पष्टतया उद्घोषितं। विशेषे भवन्तः जानन्ति विशेषे सामान्यम् अनुस्यूतं भवति। यथा कमपि वृक्षं दर्शयित्वा यदि कश्चित् कथयेत् अयं वृक्षविशेषः इति, भवतु स आम्रवृक्षः, किन्तु तस्मिन् आम्रवृक्षे वृक्षत्वं वर्तते न वा, वृक्षत्वसामान्यं वर्तते न वा, तथैव पुरुषविशेषे पुरुषत्वसामान्यं वर्तते न वा, वर्तते एव इति भवन्तः सर्वे स्वीकुर्वन्ति। यथा आम्रवृक्षे
आम्र नामके वृक्ष विशेषे वृक्षत्व रूपम सामान्य मनुष्ययुतम भवति तथा पुरुष विशेषे विशेष इत्युक्ते पुरुषत्व रूपम सामान्य मनुष्ययुतम भवति। सांख्येन च स्पष्ट रूपेण पुरुषतत्वं स्वीकृतम्। पुरुष विशेषश्च न पुरुषतत्वात् भिन्नः अपितु सोऽपि पुरुष एव। इदमेव तस्य वैशिष्ट्यं यत् यथा जीवात्म पुरुषः क्लेशकर्म विपाकाशयैः परामृष्टो भवति न तथा ईश्वरः। स तु त्रिषु अपि कालेषु न कदापि क्लेशकर्मादि परामृष्टो भवति। अत्र इदम् अवधेयं यत् सांख्येन मूलतः तत्त्वद्वयं स्वीकृतं। सांख्येन मूलतः तत्त्वद्वयं स्वीकृतं जडतत्वं प्रकृतिः चेतनतत्वं पुरुषश्चेति। प्रकृतिरिति कथनेन प्रकृतिः किञ्च तस्याः त्रयोविंशतिविकाराः गृह्यन्ते। पुरुष इति कथनेन च जीवात्मपुरुषः ईश्वरश्चेति द्वावपि गृह्येते। अतएव ईश्वरस्य पुरुषान्तर्गतत्वात् पृथक्त्वया ईश्वरस्य चर्चा सांख्येन न कृता इति सांख्यं सेश्वरदर्शनं न तु निरीश्वरदर्शनं। किंच उभयोरपि दर्शनयोः समानप्रवर्तकत्वे सिद्धे एकेनैव आचार्येण प्रवर्तितयोः द्वयोरपि दर्शनयोः एकम् ईश्वरवादी दर्शनम् अपरं च निरीश्वरवादी दर्शनम् इति कथं भवितुमर्हति। अतः सांख्यं निरीश्वरवादी इति कथनं नूनं भ्रममूलकं प्रतिभाति इति मे मतिः। सांख्यदर्शनस्य शेश्वरत्व प्रतिपादना समय वर्तते न वा? योग विषये किंचित् वक्तव्यं। सांख्यदर्शनस्य शेश्वरत्व प्रतिपादनानन्तरं सम्प्रति योगदर्शने ईश्वर विषये दशक्षणा भवतु। योगदर्शने ईश्वर विषये किंचित् अत्र विचार्यते। योगदर्शने कस्मिन् प्रसंगे ईश्वरस्य चर्चा विहिता इति प्रथमं विमर्शनीयम्। पातंजल योगसूत्रस्य प्रथमपादे असंप्रज्ञात समाधि निरूपण प्रसंगे सूत्रकारेण उक्तं श्रद्धा वीर्य स्मृति समाधि प्रज्ञा पूर्वक इतरेषाम् इति। अर्थात उपाय प्रत्ययः असंप्रज्ञात समाधि एकः उपाय भव प्रत्ययः असंप्रज्ञात समाधि भवति, अपरः उपाय प्रत्ययः असंप्रज्ञात समाधि भवति। तत्र उपाय प्रत्ययः असंप्रज्ञात समाधि इतरेषाम् अर्थात योगिनां भवति। तत्र श्रद्धा वीर्यं स्मृतिः समाधिः प्रज्ञा चेति उपायाः सन्ति। उपायभेदेन संवेगभेदेन च योगिनोऽपि नवविधाः भवन्ति। तेषु अधिमात्र तीव्र संवेगस्य अधिमात्रोपायस्य योगिनः समाधिलाभः आसन्नतमो भवति, समाधिफलं च शीघ्र संपाद्यं भवति इति। मृदुमध्यादिमात्रत्वात् ततोपि विशेषः इति सूत्रेण महर्षिणा पतंजलिना प्रतिपादितं। तत्र इयं जिज्ञासा भवति, किम् एतस्मादेव आसन्नतमः समाधिर्भवति अथ अस्य लाभे भवति अन्योपि कश्चित् उपायो न वाति। व्यासभाष्यम् अस्याः एव जिज्ञासा अवतरणिका वर्तते व्यासभाष्ये। अस्याः एव जिज्ञासायाः उपशमनार्थं सूत्रकारेण उक्तम् ईश्वर प्रणिधानात् वा इति। प्रकर्षेण निधीयते मनः अनेन इति प्रणिधानं भक्ति विशेषः। ईश्वरस्य भक्ति विशेषादेव आसन्नतमः समाधिलाभः समाधिफलं च भवति। यतो हि भक्ति विशेषात् आवर्जितः ईश्वरः संकल्पमात्रेण तं योगिनम् अनुगृह्णाति। अस्मिन्नेव प्रसंगे योगदर्शने ईश्वरस्य चर्चा प्रारब्धा। सम्प्रति इयं शंका जागर्ति यत् प्रकृतिः पुरुषश्चेति तत्त्वद्वयेनैव सर्वमपि जगद्व्याप्तं वर्तते। समग्रोऽपि अचेतनः संसारः अव्यक्तस्य प्रकृतेः व्यक्तरूपं वर्तते। जीवाश्च सर्वे चेतनाः पुरुषाः। तर्हि चेतना चेतन तत्त्वद्वयातिरिक्तं किमिदम् ईश्वरनामकं तत्त्वमिति। अस्याः शंकायाः समाधानं कुर्वता सूत्रकारेण उक्तं क्लेशकर्म विपाकाशयैरपरामृष्टः पुरुषविशेषः ईश्वरः इति। अर्थात् ईश्वरः प्रकृतिपुरुषरूपतत्त्वद्वयातिरिक्तं किमपि नवीनं तत्त्वं नास्ति, अपितु पुरुषविशेष एव। अर्थात् पुरुष एव
यथा वृक्ष विशेषो न वृक्षात् भिन्नः तद्वत् पुरुष विशेषोपि न पुरुषतत्वात् भिन्नः अतएव योगवार्तिक कृता विज्ञान भिक्षुना स्पष्टतया उक्तं तथा च ईश्वरस्य पुरुषे अंतर्भावः तद् उपाधेः प्रधाने इति भावः। एतावता पर्यालोचनेन इदं सुस्पष्टं जब योग दर्शनम षड्विंशति तत्ववादी दर्शनम सांख्य दर्शनम च पंचविंशति तत्ववादी दर्शनम इति यत् कथनम तत् सर्वांशतः सत्यमिति न वक्तुं शक्यते। उभयोरपि पंचविंशति तत्ववादित्वम् अव्याहतम्। सम्प्रति अयं प्रश्नः समुदेति यद् ईश्वरो यदि पुरुषविशेषः तर्हि कस्तस्य विशेषः? प्रश्नस्य अस्य समाधानं सूत्रकारेण क्लेशकर्म विपाकाशयरपरामृष्टः इति विशेषणेन प्रदत्तम्। तथा ही क्लेशाः भवन्तः जानन्ति अविद्यास्मिता रागद्वेषाभिनिवेशाः पंचक्लेशाः कुशलाकुशलानि कर्माणि अत्र धर्माधर्मरूप कर्मजन्य संस्कार एव अभेदोपचारेण कर्मपदेन उक्तः। कर्मजन्य संस्कारस्य फलमेव विपाकः जात्यायुर्भोगरूपः सतिमूले तद्विपाको जात्यायुर्भोगः इति तत्र सूत्रं वर्तते। तस्मात् विपाकात् जातत्वात् तदनुगुणा वासना एव आशयाः आसमन्तात् चित्तभूमौ शेरते इति आशयाः वासनाः इत्यर्थः। येभिः क्लेशादिभिः अपरामृष्टः च पुरुषः स एव पुरुषविशेषः ईश्वरः। एतावता क्लेशकर्म विपाकासरे अपरामृष्टत्वम् असंपृक्तत्वमेव ईश्वरस्य पुरुषान्तरेभ्यो वैशिष्ट्यं वर्तते। जीवेश्वरयोर्भेदः। पुनरपि अत्र इयं जिज्ञासा जायते यद् असंगो ह्ययं पुरुषः अतः साधारण पुरुषोपि वस्तुतः क्लेशादिभिर् असंपृक्त एव भवति न तु संपृक्तः। तर्हि को विशेषः ईश्वरस्य? अत्र उच्यते यद्यपि असंगे पुरुषे क्लेशादयो न भवन्ति भवन्ति च मनसि तथापि ते मनसि वर्तमानाः पुरुषे व्यपदिश्यन्ते उपचर्यन्ते। तथा च कथ्यते स हि पुरुषः तस्य फलस्य भोक्ता इति। एतदेव स्पष्टीकुर्वता योगवार्तिककारेण उक्तम् आचार्य विज्ञान भिक्षुना हि अर्थात् यस्मात् स पुरुषः तस्य फलस्य अर्थात् सुखदुःखयोः स्वस्मिन् प्रतिबिम्बितयोः सुखदुःखयोः इत्यस्य विशेषणं वर्तते। स्वस्मिन् प्रतिबिम्बितयोः सुखदुःखयोः भोक्ता भवति इत्यर्थः। भाष्यकृता व्यासदेवेनापि एकः दृष्टान्तः अत्र प्रदत्तः। यथा जयः पराजयो वा योद्धृषु वर्तमानः स्वामिनि व्यपदिश्यते इति तथैव बुद्धिगताः क्लेशादयः अपि बुद्धिप्रतिबिम्बिते पुरुषे उपचर्यन्ते येन पुरुषः अहं दुःखी अहं सुखी इत्येवं रूपेण आत्मानं तत्फलस्य भोक्तारं मन्यते। अतः पुरुषे भोगव्यपदेश एव जीवात्मपुरुषे क्लेशादि परामृष्टत्वं कथ्यते। किन्तु यो हि पुरुषः एवं विधेन व्यपदिष्टेनापि भोगेन अर्थात् उपचरितेनापि भोगेन अपरामृष्टः असंपृक्तः स पुरुषविशेषः अर्थात् विशिष्टः पुरुषः विलक्षणः पुरुषः ईश्वरः इति। तदित्थं जीवात्मपुरुषे भोगव्यपदेशो भवति ईश्वरे भोगव्यपदेशोऽपि न भवति इति जीवेश्वरयोः कश्चन भेदः। ईश्वरमुक्तपुरुषयोः सम्प्रति ईश्वरमुक्तपुरुषयोः किञ्च ईश्वरप्रकृतिलीनयोः को भेदः इति प्रतिपाद्यते। बहवः एवं विधाः केवलिनः अर्थात् मुक्तपुरुषाः सन्ति ये प्राकृतबन्धः वैकारिकबन्धः दक्षिणाबन्धश्चेति बन्धत्रयं छित्त्वा कैवल्यं प्राप्ताः। तेपि क्लेशादिभिः अपरामृष्टाः भवन्ति। ते मुक्तपुरुषाः अपि क्लेशादिभिः अपरामृष्टाः भवन्ति। तर्हि तैः मुक्तपुरुषैः ईश्वरस्य को भेदः? अत्र उच्यते ईश्वरस्य तेन बन्धत्रयेन सह सम्बन्धः न कदापि पूर्वस्मिन् काले आसीत् न वा भविष्यति काले कदापि भवितुमर्हति। अत्रेदमवधेयं यत् ये सम्प्रति मुक्ताः तेषां पूर्वं बन्धदशा आसीत्। बन्धमन्तरा मोक्षस्य प्रश्न एव कुतः? एतावता मुक्तानां पूर्वाबन्धकोटिः
तत्र व्यासभाष्ये उक्तं बन्धदशा भवति, किन्तु ईश्वरस्य नैवं बन्धदशा प्रज्ञायते। ईश्वरस्तु न कदापि मुक्तो येन तस्य पूर्वाबन्धकोटिरनुमिता स्यात्। एवमेव ये प्रकृतिलीनाः भवन्ति तेषाम् उत्तराबन्धकोटिः भवति, अर्थात् परवर्तिनी बन्धदशा सम्भाव्यते। प्रकृतिलयानां विषये वायुपुराणे प्रोक्तं दशमन्वन्तराणीह तिष्ठन्तीन्द्रियचिन्तकाः भौतिकास्तु शतं पूर्णं सहस्रम् आभिमानिकाः बौद्धा दशसहस्राणि तिष्ठन्ति विगतज्वराः पूर्णं शतसहस्रं तु तिष्ठन्त्यव्यक्तचिन्तकाः निर्गुणं पुरुषं प्राप्य कालसंख्या न विद्यते। व्याख्यानस्य आवश्यकता नास्ति। तदित्थं प्रकृतिलीनाः शतसहस्रमन्वन्तराणि यावत् प्रकृतिलीनावस्थायां तिष्ठन्ति, तदनन्तरम् अधिकारवशात् ते पुनरपि संसारे अवतीर्णा भवन्ति, एतावता तेषाम् उत्तराबन्धनदशा सम्भाव्यते। किन्तु ईश्वरस्य उत्तराबन्धनदशापि न भवति। स तु सदैव मुक्तः सदैव ईश्वरः, अर्थात् तस्य ऐश्वर्ये न कदापि न्यूनता भवति। अत्र तत्त्ववैशारदीकारेण आचार्य वाचस्पतिमिश्रेण इयं शङ्का उद्भाविता यत् ज्ञानक्रिये हि चित्शक्त्यात्मकस्य अपरिणामिनः ईश्वरस्य न सम्भवतः, यतो हि ज्ञानक्रिये रजस्तमोरहितविशुद्धसत्त्वाश्रये भवतः। अर्थात् ज्ञानशक्तिः क्रियाशक्तिश्च चित्तसत्त्वस्य धर्मौ वर्तेते। अविद्या प्रभव चित्तसत्त्वसमुत्कर्षेण सह च नित्यमुक्तस्य ईश्वरस्य स्वस्वामी भाव संबंधो नैव संभवति। अतएव ईश्वरे ज्ञानशक्तेः क्रियाशक्तेश्च स्वीकारो दोषावहः। अत्र भाष्यकारः समाधत्ते प्रकृष्टसत्त्वोपादानात् इति, अर्थात् सामान्यजनस्य इव ईश्वरस्य चित्तसत्त्वेन सह स्वस्वामी भाव संबंधः अविद्यानिमित्तको न भवति, अपितु मृत्युस्वरूप महार्णवात् त्रिविधतापैस्तप्तान् प्राणिनः उद्धरिष्यामि इति ज्ञानधर्मोपदेशेन इति विचार्य अविद्यया अपरामृष्टः अपि ईश्वरः प्रकृष्टचित्तसत्त्वम् उपादत्ते। यतो हि ज्ञानक्रिया सामर्थ्यातिशय संपत्तिमन्तरेण ज्ञानधर्मोपदेशो न संभवति। ज्ञानक्रिया सामर्थ्यातिशया संपत्तिश्च अपहत रजस्तमोमल विशुद्ध सत्त्वोपादानं विना न संभवति। एतत् सर्वम् आलोच्य अविद्यया अपरामृष्टोऽपि भगवान् सत्त्वप्रकर्षम् उपादत्ते। यदि ईश्वरचित्तसत्त्वयोः स्वस्वामी भाव संबंधः अविद्यानिमित्तकोऽपि स्वीक्रियेत, तथापि अत्र न दोषः स्यात् इति तत्त्ववैशारदीकारः एवं समाधत्ते। यः खलु अविद्यायास्तत्त्वं न जानाति स एव अविद्याभिमानी, अर्थात् भ्रान्तो भवति। यस्य अविद्याम् अविद्यात्वेन गृह्णाति स न कदापि भ्रान्तो भवति। विषयेऽस्मिन् आचार्य वाचस्पतिमिश्रेण एकः दृष्टान्तोऽपि तत्र प्रस्तुतः। तथा हि यथा कश्चित् नटः स्वस्मिन् रामत्वम् आरोप्य तास्ताः चेष्टाः दर्शयन् न भ्रान्तो भवति। स जानाति यत् तस्य इदं रामादिरूपम् आहार्यं न तात्विकम् अस्ति। तथैव अविद्याम् अविद्यात्वेन सेवमानः ईश्वरः अविद्यया अपरामृष्ट एव भवति, न तु परामृष्टः। एतावता तस्य नित्यज्ञानत्वमपि अबाधितं भवति। समयः कश्चित् अस्ति अथवा समापनीयं भवतु? हाँ, भवतु। एवं तत्र बहवः तावत् प्रश्नाः वर्तन्ते, बहूनि समाधानानि सन्ति। तर्हि तस्य स तावत् तद्विषये तावत् उक्तं, स सर्वज्ञः वर्तते ईश्वरः, तत्र निरतिशयं सर्वज्ञबीजम् इति सूत्रेण उक्तं यत् तस्मिन् ईश्वरे सर्वज्ञत्वस्य अतीन्द्रिय ज्ञानरूपं बीजं निरतिशयं भवति, परां काष्ठां प्राप्तं भवति इत्यर्थः। भूतभविष्यद्वर्तमानकालेषु एकैकस्य समुच्चयेन वा विद्यमानानाम् अतीन्द्रियाणां पदार्थानां ज्ञानम् अल्पं बहु वा कस्यचित् भवति।
अस्य इदं तात्पर्यं यथा यथा प्राणिषु इदं ज्ञानं वर्धते तथा तथा सर्वज्ञतां प्रति तद् वर्धते तद्धि ज्ञानं वर्धमानं यस्मिन् पुरुषे निरतिशयं भवति स सर्वज्ञो भवति स च ईश्वरः इति तत्र वायुपुराणे उक्तं सर्वज्ञता तृप्तिरनादिबोधः स्वतन्त्रता नित्यमलुप्तशक्तिः अनन्तशक्तिश्च विभोर्विधिज्ञा षडाहुरङ्गानि महेश्वरस्य भवतु। किञ्च ईश्वरस्य विषये अपरमपि इदं सूत्रं वर्तते स पूर्वेषामपि गुरोः कालेन नवच्छेदात् अर्थात् स ईश्वरः ब्रह्म विष्णु महेश्वरादीनां कपिलादीनां च पूर्वपूर्वसर्गोत्पन्नानाम् उपदेस्त्रीणामपि उपदेष्टा वर्तते तद् यतो हि अन्ये ब्रह्मादयः कालेन अवच्छिद्यन्ते ईश्वरस्तु नावच्छिद्यते इति विशेषः। स ईश्वरः यथा सृष्टेरारम्भे सर्वोत्कृष्टरूपेण प्रतिष्ठितः आसीत् तथैव अतिक्रान्तसर्गादिष्वपि स तथैव विद्यमानो भवति इति ईश्वरस्य वैशिष्ट्यं। किञ्च अस्य ईश्वरस्य वाचकः शब्दः प्रणवः वर्तते तस्य वाचकः प्रणवः इति सूत्रेण एतत् सर्वं प्रतिपादितं। तत्र वस्तुतः समयः स्वल्पः वर्तते मया कदाचित् अधिकः कालः गृहीतः वक्तव्यं बहु भवति शास्त्रं तावत् अनन्तं वर्तते। नाहं वच्मि यदहं वच्मि तदेव प्रमाणमिति केवलं शास्त्राणि उद्धृत्य शास्त्रप्रमाणम् उद्धृत्य यत्किञ्चित् मया अत्र प्रतिपादितं यत्किञ्चित् सामान्यं ज्ञानं मदीयं वर्तते तदधिकृत्य मया किञ्चित् अत्र प्रतिपादितं। यदि कदाचित् केषाञ्चित् अत्र क्लेशः स्यात् तर्हि अयं जनः क्षन्तव्यः इत्युक्त्वा अहं विरमामि। धन्यवादः। हाँ नहीं नित्यमुक्तास्तु न केऽपि वस्तुतः भवन्ति वस्तुतः ईश्वरः एव नित्यमुक्तः वस्तुतः ईश्वरः एव नित्यमुक्तः। हाँ हाँ किन्तु नित्यमुक्तत्वम् ईश्वरस्यैव स्वीक्रियते। हाँ नहीं तथा नास्ति। वस्तुतः किं वर्तते श्रूयतां भगवता भर्तृहरिणा एकं वाक्यम् उक्तं वर्तते संज्ञासु केवलमयं विदुषां विवादः। तत्तत् संज्ञाम् अधिकृत्य विदुषां विवादो भवति। अयं कालः समन्वयस्य कालः वर्तते। अस्माभिः सर्वशास्त्राणां कश्चन समन्वयः एव चिन्तनीयः। यदा अस्माकं मित्रवर्यैः आचार्य श्रीपादसुब्रह्मण्यमहाभागैः न्यायदर्शनरीत्या ईश्वरस्य प्रतिपादनं कृतमासीत् तत्र मया अनुभूतं बहवः सिद्धान्ताः साङ्ख्यैः सह समानाः एव वर्तन्ते तत्र वस्तुतः विरोधः नास्ति। अतः तत्तत् शास्त्रदृष्ट्या तावत् विचारः वर्तते। मार्गाः अनेके भवन्ति। त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्यात् ऋजुकुटिलनानापथजुषां नृणाम् एको गम्यस्त्वमसि पयसाम् अर्णवैव गम्यस्तु एक एव मार्गाः भिन्नाः भवन्तु नाम। धन्यवादाः। किम् अन्तरापायश्च इति ततः प्रत्यक्तत्वाधिगमः अन्तरापायश्च इति सूत्रं भवति। ततः ईश्वरात् प्रत्यक्तत्वाधिगमः इति ईश्वरः दक्षिणामूर्तिः उपदिशति वा अथवा ईश्वरज्ञानात् प्रत्यक्ज्ञानं भवति इत्युक्ते ईश्वरे प्रत्यक् अभेदः अस्मात् सूत्रात् ज्ञायते वा इति शङ्का जायते। प्रत्यक्षेतनस्तु आत्मा अपि वर्तते तावत् प्रतीपम् अंचति इति प्रत्यक्षेतनः। अतः वस्तुतः जीवात्मा परमात्मनोः वस्तुतः भेदो न भवति। यद्यपि भवद्भिः पुनरुच्यताम् अयं वेदान्तस्य सिद्धान्तः इति किन्तु अहं यथा विचारयामि वस्तुतः साङ्ख्यवेदान्तयोः तत्र वास्तविकः भेदः नास्ति। संसारदृष्टा व्यवहार वेदान्तदर्शनेन या व्यावहारिकी सत्ता स्वीकृता तया दृष्ट्या तावत् साङ्ख्यदर्शनं प्रतिपादयति इत्यहं मन्ये।
भवद्भिः हा। सर्वदर्शनसमन्वयार्थं तावत् एवं विशदीक्रियते चेत् न कोऽपि क्लेशः। हा। अस्तु, सर्वदर्शनसमन्वयः क्रियते चेत् भवद्भिः अन्यः विषयः अपि प्रतिपादितः। कपिलः साक्षात् हिरण्यगर्भः परमात्मैव इति। अस्तु नाम, इदानीं बुद्धः कः? कः? बुद्धः, बुद्धावतारः इत्युच्यते किल? पुत्रः बौद्धदर्शनं। बुद्धः बौद्धदर्शनं केन प्रतिपादितं? बुद्धेन। बुद्धेन गौतम सः परमात्मनः अवतार एव। न अवतारस्तु अतः- स्वीक्रियते, कपिलोपि अवतारविशेषः एव। कपिलः अवतारविशेषः आदिविद्वान् निर्माणचित्तमधिष्ठाय परमर्षिः कारुण्यात् आसुरे तन्त्रं प्रोवाच इति उक्तं। तत् तत्र अवतारः एव कपिलोऽपि सः वर्तते। विषयः पूर्णतया अवतारस्तु अङ्गीकृतः। साङ्ख्यैः योगैश्च स्वीक्रियते एव। अतः निरीश्वरसाङ्ख्यं कपिलेनैव प्रतिपादितम् इति उच्यते चेत् को दोषः इति मया पृच्छ्यते। किम्? यथा बुद्धः नास्तिकदर्शनम् उपदिष्टवान्, नै नै तद्वत् एतादृश नास्तिक साङ्ख्यदर्शनमपि उपदिशतु कपिलः भगवान्। नै नै को दोषः? बुद्धः भवतु नाम अवतारविशेषः, किन्तु सिद्धान्तः अस्मदपेक्षया भिन्नः। तत्र वेदमूलकमिदं दर्शनं वर्तते, तत् वेदविरोधी दर्शनं वर्तते। न, वेदविरोधी अत एव दर्शनम् इति न- इति न। नास्तिको वेदनिन्दकः इति उक्तम्। अत्र अन्यः कश्चन विषयः अस्ति। हा? एवम् एवम्। अस्तु, इदानीं सर्वत्र किं भवति चेत् ये वेदान्तिनः सन्ति त एव सर्वेषु दर्शनेषु विशेषतः परिश्रमं कृतवन्तः। एवम् इदानीम् ईश्वर अस्तित्ववादविषये किञ्चन नैयायिकदर्शने क्रियते। मङ्गलवादः इति कश्चन प्रस्तूयते। एवं। मङ्गलवादः तत्र प्रस्तुतो वा न वा इत्येव विचारः। कुत्र सिद्धान्तपुत्तावल्यां। वस्तुतः सर्वेपि तत्र अन्ततो सिद्धान्ताः- गत्वा नै, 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 शिष्टाचारविषयत्वात् एतत् नै, नै, कर्तव्यम् इति चेत् मङ्गलवादस्तु केवलं तत्र- तत्र युक्तिः नास्ति। नै एवं वर्तते। तत्र तत्र यथा अहं वच्मि, अस्माकं श्रद्धैव नै, कारणम् नै, इति मन्ये। मङ्गलवादस्तु पृथक्तया तत्र न चर्चितः। तत् यथा प्रमाणविषयेपि प्रमाणस्य किमपि लक्षणं साङ्ख्येन न कृतम्। अत एव वाचस्पतिमिश्रेण साङ्ख्यतत्त्वकौमुद्याम् उक्तं प्रमाणमिति समाख्या। एते मीमांसकाः सन्ति। समाख्या यौगिकः शब्दः, श्रुतिलिङ्गवाक्यप्रमाण स्थान समाख्या इति केवलं वादार्थं षट्प्रमाणानि उच्यते। यानि वर्तन्ते, नै तत्र यथा प्रमाणं तावत् समाख्या अर्थात् यौगिकः शब्दः। तर्हि योगेन प्रमीयते येन तत् प्रमाणमिति योगेन प्रमाण प्रति यत् कारणं तत्तावत् प्रमाणमिति कृत्वा साङ्ख्येन प्रमाणस्य लक्षणं न कृतं। प्रमाणभेदाः तत्र उक्ताः। अतएव अन्यैः ये सिद्धान्ताः प्रतिपादिताः ते अस्वीकरणीया एव नास्ति किमपि मतं। धन्यवादः। इदानीम् अयं विषयः प्रस्तोतव्यः अस्ति। आम् आम् किं महाभागवते आम् तत्त्वसङ्ख्यानावसरे यदा पञ्चविंशतितत्त्वानि प्रतिपादितानि तदा जीवेश्वरयोरभेदं मत्वा पञ्चविंशतिः। जे तत्र बहूनि सङ्ख्यानानि प्रतिपादितानि तत्त्वविषये। एवं षडेव इति एकं मतं, सप्तैव इति एकं मतम्, एवम् एकादशैव द्वादशैव त्रयोदश पुनः षोडश सप्तदश अपि च चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः एवम् एवं तत्र वर्तते। इत्येवं परिगणनावसरे षट् इति पक्षे पञ्चविंशतितत्त्वपक्षे च वस्तुतः जीवेश्वरयोरभेदं परिगण्य इति तत्र प्रतिपादितम्। आम् आम् अभेदं परिगण्य तद्वद् भवदुक्तरीत्या संवदति इदं मया मदीयं एवम् एवमेव साधु। साङ्ख्ययोग पृथक्पाद प्रबोधिन्धन पंडिता इति अत्र साङ्ख्यार्थः ज्ञानं ज्ञानयोगः, योगार्थः कर्मयोगः। ये लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। अत्र साङ्ख्यशब्दस्य अर्थः ज्ञानयोगः, कर्मशब्दस्य अर्थः कर्मयोगः। साङ्ख्यशब्दस्य कोऽर्थः इति विचारे सति भगवान् स्वयं श्रूयतां किञ्चित् ममापि द्वितीयाध्यायस्य नाम तावत् साङ्ख्यं वर्तते। साङ्ख्यं किं वर्तते? संख्याम् अधिकृत्य कृतं शास्त्रं साङ्ख्यं वर्तते। संख्याशब्दस्य अर्थद्वयं वर्तते। संख्याशब्दस्य एकः प्रसिद्धः अर्थः गणना वर्तते। संख्याशब्दस्य
अपरः अर्थः वर्तते सम्यक् ज्ञानम् अर्थात् सम्यक् ज्ञानं संख्या ताम अधिकृत्य कृतं शास्त्रं सांख्यं। तर्हि संख्या ज्ञान सम्यक् ज्ञानयोः को भेदः? यथा एकस्मिन् पारदर्शी पात्रे जलं संस्थाप्य यदि कश्चित् पृच्छते अयि भोः अस्मिन् पात्रे किम् अस्ति, स वदति जलमस्ति। अपरस्मिन् पारदर्शी पात्रे दुग्धं स्थापयित्वा यदि पृच्छते अयि भोः अत्र किम् अस्ति, स कथयति दुग्धमस्ति। तत्समक्षमेव उभयोः मेलनं यदि एकस्मिन् बृहत् पारदर्शी पात्रे क्रियेत यदि पृच्छ्येत अयि भोः अत्र किम् अस्ति, तदा किं वदेत्? भवतु प्रायः स्वल्पीयांश एव तथा वदन्ति, किन्तु भवतु जलमिश्रितमस्ति तर्हि भवन्तः पृथक् कुर्वन्तु। अपि अस्ति शक्तिः तादृशी? यस्मिन् ज्ञाने तादृशी शक्तिः भवति तदेव विविच्य ज्ञानं, विविच्य अर्थात् पृथक्कृत्य ज्ञानं। जलं पृथक् दुग्धं च पृथक्, तथैव जडतत्त्वं पृथक् चेतनतत्त्वं च पृथक् इति उभयोः पृथक्तया यत् ज्ञानं विवेकज्ञानं तदेव सांख्यपदवाच्यं। तदेव द्वितीयाध्याये प्रोक्तं न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। तर्हि एतावता जड़चेतनयोः कश्चन भेद एव तत्र प्रतिपादिकः, स एव सत्त्वपुरुषान्यता ख्यातिपदवाच्यः इत्यहं वच्मि। भवतु अत्र प्रसङ्गः, अत्र भगवतः प्रसङ्गः लोकेस्मिन् द्विविधा निष्ठा भवतु, साङ्ख्यनिष्ठा अपि वर्तते योगनिष्ठा अपि।